हमर अहाँके कृपा से माँ सब काज भऽ रहल यऽ। करै छी माँ सरस्वती हमर नाम भऽ रहल यऽ। हमर अहीँके कृपा से माँ सब काज भऽ रहल यऽ। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। मङ्गलं भगवान् विष्णु मङ्गलं गरुड़ध्वज मङ्गलं पुण्डरीकाक्ष मङ्गलाय तनोहरि। शुभं करोति कल्याणम् आरोग्यं धन सम्पदा शत्रु बुद्धि विनाशाय दीप ज्योति नमस्तुते। सर्वमङ्गल मङ्गले शिवे सर्वार्थ साधिके शरण्ये त्र्यम्बिके गौरी नारायणी नमस्तुते। प्रथमं भारती नामं द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहिनी पञ्चमं जगत्ख्वाता षष्ठं वागेश्वरी तथा सप्तमं कुमुदि प्रोक्तं अष्टमं ब्रह्मचारिणी नवमं बुद्धिमाता च दशमं वरदायिनी एकादशं चन्द्रकान्ता द्वादशं भुवनेश्वरी द्वादशैतानि नामानि त्रिसन्ध्याय पठे नर सप्तजन्म कृतं पापम् स्मर्याणि विनाशति। सरस्वती महाभागे विद्ये कमललोचने विश्वरूपे विशालाक्षी विद्या देहि नमस्तुते। सब गोटेके माँ सरस्वतीके अवतरण दिवसके बहुत बहुत शुभकामना। सब पर माँके कृपा बनल रहए। जय माँ सरस्वती, जय मिथिला।